श्रीसङ्कष्टनाशन विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशङ्ख पद्मारि हस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशङ्ख पद्मारि हस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशङ्ख पद्मारि हस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशङ्ख पद्मारि हस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशङ्ख पद्मारि हस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे
शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यशन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते। भुजङ्गेश तल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे। विधात्रादिसर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे। भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यशन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते। भुजङ्गेश तल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे। विधात्रादिसर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे। भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यशन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते। भुजङ्गेश तल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे। विधात्रादिसर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे। भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यशन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते। भुजङ्गेश तल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दयायात्रिहन्त्रे। विधात्रादिसर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारिहस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे। भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यशन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते। भुजङ्गेश तल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः
नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योदया यात्रिहन्त्रे विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशंख पद्मारि हस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योदया यात्रिहन्त्रे विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशंख पद्मारि हस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योदया यात्रिहन्त्रे विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशंख पद्मारि हस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योदया यात्रिहन्त्रे विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशंख पद्मारि हस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्योदया यात्रिहन्त्रे विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशंख पद्मारि हस्तायतेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः नारद उवाच
संकष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे विधात्रादिसर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारि हस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे विधात्रादिसर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारि हस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे विधात्रादिसर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारि हस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे विधात्रादिसर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारि हस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते भुजङ्गेशतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत्पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे विधात्रादिसर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारि हस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय
मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते। भुजङ्गेश तल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन् नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे। विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारि हस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे। भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते। भुजङ्गेश तल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन् नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। पुनर्दैत्यान् समायान्तान् दृष्ट्वा देवः सवासवः भयाप्रकम्पितः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवा ऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तकार्यो दया यात्रिहन्त्रे। विधात्रादि सर्ग स्थिति ध्वंसकर्त्रे गदाशङ्खपद्मारि हस्ताय तेस्तु रमावल्लभायासुराणां निहन्त्रे। भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मः। नमो दैत्यसन्तापितामृत्यदुःखा चलध्वंसदम्बोलये विष्णवे ते। भुजङ्गेश तल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्मः। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत्पठेन् नरः स कदाचित् सङ्कटः पीड्यते कृपया हरे। इति श्रीपद्मपुराणे पृथुनारदसंवादे सङ्कष्टनाशन विष्णुस्तोत्रम् श्रीनारायणार्पणमस्तु। ॐ श्रीनारायणाय नमः।